गुरुराघवेन्द्रं मनीषं भजामि गुरुराघवेन्द्रम् अनीशं भजामि गुरुराघवेन्द्रम् अनीशं भजामि वरयति मुनिपूज्यं सदा मन्त्रालयवासं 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 गुरुराघवेन्द्रम् परतत्त्वसारम् परतत्त्वसारं परमानन्दसान्द्रं परतत्त्वसारं परमानन्दसारं परतत्त्वसारं परमानन्दसान्द्रं परतत्त्वसारं परमानन्दसान्द्रं परमशान्तरूपम् परमशान्तरूपं परिपूर्णगुरुतीर्थं परमशान्तरूपं परिपूर्णगुरुतीर्थं परतत्त्वसारं परमानन्दसान्द्रं परमशान्तरूपं परिपूर्णगुरुतीर्थं गुरुराघवेन्द्रम् अनीशं भजामि वरयति मुनिपूज्यं सदा मन्त्रालयवासं गुरुराघवेन्द्रम् दशरथनन्दनाराधकम् दशरथनन्दनाराधकं श्रीसुधीन्द्रतीर्थप्रियशिष्यम् दशरथनन्दनाराधकं श्रीसुधीन्द्रतीर्थप्रियशिष्यम् परमद्वैत सिद्धान्त बोधकं परमद्वैत सिद्धान्त बोधकं बालदासादिवन्दितं पङ्कजचरणं द्वैत सिद्धान्त बोधकं बालदासादिवन्दितं पङ्कजचरणं त्रिरमणिमालं धृतमणिमालं करकमण्डलुं काषायधरं करुणापाङ्गं धृतमणिमालं करकमण्डलुं काषायधरं करुणापाङ्गं दीनजनभक्तभवरोगहरं दिव्यतुङ्गभद्राविहारं गुरुराघवेन्द्रम् धृतमणिमालं करकमण्डलुं काषायधरं करुणापाङ्गं दीनजनभक्तभवरोगहरं दिव्यतुङ्गभद्राविहारं गुरुराघवेन्द्रम् अनीशं भजामि वरयति मुनिपूज्यं
पूज्यं सदा मन्त्रालयवासं सदा मन्त्रालयवासं सदा मन्त्रालयवासं गुरुराघवेन्द्रम् अनिशम् भजाम्यहम्